अथ अष्टमोऽध्यायः श्रीभगवानुवाच किं तद्ब्रह्म किमाध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् अधिदैवं किमुच्यते अधियज्ञ कथं कोत्र देहेऽस्मिन् मधुसूदन प्रयाणकाले च कथं ज्ञेयोऽसि नियतात्मभिः श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावाध्यात्ममुच्यते भूतभावोद्भवाकारो विसर्गः कर्म संहितः अधिभूतं क्षरो भावः पुरुषश्चरिदैवतम् अधियज्ञोऽहमेवात्र देहे देहभृताम्बरः अन्तकाले च मामेव स्मरन्मुक्त्वा कलेवरम् यः प्रयाति समद्भावम् याति नास्त्यन्त्र संशयः यं यं व्यापि स्मरन् भावम् त्यजत्यन्ते कलेवरम् तं तमेवैति कौन्तेय सदा तद्भवभावितः तस्मात् सर्वेषु कालेषु मामनुस्मरयुध्य च मय्यर्पितमनोबुद्धि मामुवेशस्य संशयः अभ्यासयोगयुक्तेन चेतसानानिगामिना परमं पुरुषं देव्यं याति पार्थानुचिन्तयः कविं पुराणम् अनुशासितारम् अनोरणीयां समनुस्मरेध्यः सर्वस्य धातारम् अचिन्त्यरूपम् आदित्यवर्णं तमसः परस्तात् प्रयाणकाले मनसाचलेन भक्त्या युक्ता योगबलेन चैव भ्रुवोर्मध्ये प्राणमामेश सम्यक् सतन्तरं समुपैति दिव्यम् यदक्षरं वेदविदो वदन्ति विशन्ति यद्यत योगीतरागा यदीक्षन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं सग्रहेण प्रवक्ष्ये सर्वद्वाराणि संयम्य मनो हृदि निरुद्ध च मूर्ध्यान्यानन्तसेवायम् आस्थितो योगधारणाम् ओमित्येकाक्षरं ब्रह्म व्यामनं मामनुस्मरं य प्रयाति चरन्तेऽहं स याति परमां गतिम् अनन्य चेत सततम् यो मां स्मरति नित्यशः तस्याः सुलभः पार्थ नित्ययुक्तस्य योगिनः मामपेत्य पुनर्जन्म दुःखालयमनास्मरम् नाप्नुवन्ति महात्मानः सोऽसिद्धिम् परमाम् गतिम् अनन्य आब्रह्म भुवनालोका पुनरागतिनोर्जुन वित्तिनोर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्मन निविद्यते सहस्रयुगपर्यन्तम् अहर्ब्रह्मणनो विदुः रात्रिं युगसहस्रान्तम् तेहो रात्रो विदो जनाम् अव्यक्ताद्व्यक्तयः सर्वा प्रभावन्त्य अहार्गमे रात्यर्गमे प्रलीयते तत्ते भाभिर्न संशके भूतग्राम स एवायम् भूत्वा भूत्वा प्रलीयते रात्यर्गमे वशः पार्थ प्रभावन्त्य अहार्गमे परस्तस्तु भवाभून्यो व्यक्तो व्यक्तात् सनातनः यः स सर्वेषु भूतेषु नश्यत्सु न विनश्यति अव्यक्तक्षर इत्युक्तस्क्षणाहु परमां गतिम् यं प्राप्य नानि वर्धन्ते तत्ताभावनमं मम पुरुषः स सः पार्थ भक्त्या लभ्यस्त्वनन्यया यस्थानस्थानि भूतानि येन सर्वमिदं ततम् यत्र काले त्वनावृत्तिम् आवृतिं चैव योगिनः यत्र काले त्वनावृत्तिं प्रयाता तातितं कालं वक्ष्यामि भरतर्षभ अग्निर्ज्योतिरः शुक्लः क्षणमासा उत्तरायणम् तत्र चान्दामसः ज्योतिर्योगी प्राप्य निवर्धते मुह्यति कश्चन ब्रह्मणो जनाः धूमो राति सता कृष्णः क्षणमासा दक्षिणायणम् तत्र चान्दामसः ज्योतिर्योगी प्राप्य निवर्धते शुक्लकृष्णे गतिह्येथे जनः शाश्वतते पुनः एकया यान्ति तावृत्तिम् आवृत्तिम् चैव योगिनः नैते श्रुतिपार्थ जानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपःषु चैव कालेषु यत्पुण्डलम् प्रतिष्ठम् अज्ञे सतम् विदित्वा योगी स्थानमुपैति चाद्यम् ॐ तत्सवितुः श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम अष्टमोऽध्यायः हरि ओम्।